ॐ श्री गणेशाय नमः। ॐ श्री सांब सदाशिवाय नमः। अथ संक्षिप्तरुद्रीपाठः। अथ ध्यानम्। ॐ वन्दे देव उमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं। शिवशङ्कराय नमः। हरिः ॐ। गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुब्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः संयन्तु त्वा द्विपदाजाश्च चतुष्पदास्त्रिपदाजाश्च खट्पदाः विछन्दाजाश्च सछन्दाः सूचिभिः संयन्तु त्वा सहस्तोमाः सह छन्दसयावृतः सह प्रेमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदृश्य धीरानुवालेभिरेरथियो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवन्तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृणवन्ति विदथे कुधीराः जदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठितारथनाभाविपाराः यस्मिन् चित्तगुं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्यानि नीयते भीषु विर्वार्जिनैव हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ। सहस्रशेरिखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वा तिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येषानो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोश्य विश्वाभूतानि त्रिपादश्यामृतं दिवि त्रिपादूर्धौ दैत्पुरुषः पादोषेह भवत् पुनः ततो विख्वं विक्रामस्सासनानसने अभि ततो विराट जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यं पशुंस्ताश्चक्रे वायव्यानारण्या ग्राम्याश्च ये तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वाजायन्त जे केचोभयादतः गावोह जग्गिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः कि प्रोक्षन् पुरुषं जातमग्रतः तेन देवाय जन्तसाध्यारिखजश्च ये यत्पुरुषं व्यदधुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरुतदस्य जद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुंशिष्णोर्द्यौः समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् कल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्मैधुमः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानानवधनन् पुरुषं पशुं यदनेन यदनिमयजन्त देवास्तानि धर्माणि प्रथमानि आसन्न देहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरशास्य विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाविदद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्यात्पति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवाग्रे तदब्रुवन्न जस्त्वेवं
ब्राह्मणो विद्या तस्य देवासन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्यां वहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाण मुम्मयि खाण सर्वलोकं मयि खाण हरिः ॐ भूः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यभौतो तैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवातनुरघोरा पापकाशिनीतया नस्तन्वासन्तमया गिरिशन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरितृताङ्कुर्माहि गुंसीः पुरुखं जगत् शिवेन वचसा त्वा गिरिशाच्छावतामसि यथा नः सर्वमिज्जगदयक्ष्मगुंसुमनाशत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिकक अहिंस सर्वाञ्जम्भयः सर्वाश जातु धान्योदराचिः पराशुभ असौजस्ताम्रो वरुणौत बभ्रुः सुमङ्गलः ये चैनगुं रुद्राभितो दिक्षुश्रिताः सहस्रशो वैखागुंहेडयीमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जाम् जासते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विसल्यो बाणमा उत अनेसन्नस्य जाइखव आभुरस्य निखङ्गधिः जाते हेतिर्मी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तो विश्वतः अथौजे खुदिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षसते खुदे निशीर्य सल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाया नातताय विष्णवे उभाभ्यामुतते नमो बाहुभ्यान्तव धन्वने मानो महान्तमुत मानो अर्भकं मानो क्षन्तमुत मानोक्षितं मानो वधीः पितरं मोत मातरं मानः प्रियासन्नो रुद्ररीरिखः मानस्तोकेतनये मानयायुखि मानो गोखुमानो अस्वेखुरीरिखः मानो वीरानुद्रभामिनो वधीरविखमन्तः सदमित्वा हवामहे ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहोजो मयि प्राणापानौ जन्मे छिद्रं चक्षुषो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य यस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कयानश्चित्रया भुवदूती सदा वृतः सखा कया सचिष्ठया वृता कस्त्वा सत्यो मदानामगुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभीखुणः सखीनामविता जरित्रिणां शतं भवास्यूतिभिः कया त्वन्नहूत्याभिप्रमन्दशे वृखन्न कयास्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवता गुंसन्नस्तपतु सूर्यः सन्नः कनकृतद्देवः पर्जन्यो अभिवरेखतु अहानिशं भवन्तु नः सगुंरात्रिः प्रतिधीयतां सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रापूखणा वाजसातौ शमिन्द्रा सोमासुविताय संजोः सन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथिविनो भवानिक्षरा निवेशनि यच्छानः सर्वसप्रथाः आपो हिष्टामयो भुवस्तानौर्जे दधातन महेरणाय चक्षसे जो वः शिवतमोरसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवोजश्च छयाय जिन्वथ आपो जनजथा च नः यौहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्विगुंहमा मित्रस्य मा चक्षुखा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुखा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुखा समीक्षामहे धृते द्विगुंहमा जोक्ते सन्दृशिजीव्या संयोक्ते सन्दृशिजीव्यासं नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैत्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे
यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप ओखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जुवस्मान् द्वेष्टियञ्च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात्त हरिः ओम स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय ओखधीकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओम विष्णोरराटमशि विष्णोः स्नप्तेस्तु विष्णोः शूरशि विष्णोर्ध्रुवोषि वैष्णवमशि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम ओम शिवो नाम शिश्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसेः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ओम विश्वानि देव सवितर्दुरितानि पराशुभ यद्भद्रं तन्नयाशुभ ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओम सर्वेखां वा एकवेदानागुंरसो यस्साम सर्वेखां एवैनमेतद्वेदानागुंरसेनाभिखिञ्चति ओम श्री सांब सदाशिवाय नमः। अथ संक्षिप्तरुद्रीपाठः। अथ ध्यानम्। ओम वन्दे देव उमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं। शिवशङ्कराय नमः। हरिः ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुब्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः संयन्तु त्वा द्विपदाजाश्च चतुष्पदास्त्रिपदाजाश्च खट्पदाः विछन्दाजाश्च सछन्दाः सूचिभिः संयन्तु त्वा सहस्तोमाः सह छन्दसया वृतः सह प्रेमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदृश्य धीरानुवालेभिरे रथियो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृणवन्ति विदथे खुधीराः जदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठितारथनाभाविपाराः यस्मिन् चित्तगुं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानि वजन्मनुख्यानि नीयते
सुविर्वार्जिन इव हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ओम सहस्रशेरिखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतः तिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येषानो जदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पूरुषः पादोश्य विश्वा भूतानि त्रिपादश्यामृतं दिवि त्रिपादूर्धौ दैत्पुरुषः पादोश्येह भवत् पुनः ततो विख्वं विक्रामस्सासनानसने अभि ततो विराट जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यम् पशुंस्ताश्चक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वाजायन्त जे केचो भयादतः गावोह जग्गिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः कि प्रोक्षन् पुरुषं जातमग्रतः तेन देवाय जन्तसाध्यारिखजश्च जे यत्पुरुषं व्यदधुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीद्बाहुराजन्यः कृतः ऊरूतदस्य जद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुंशिष्णोर्द्यौः समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् कल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्मैधुमः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानानवधनन् पुरुषं पशुं यदनेन यदनिमयजन्त देवास्तानि धर्माणि प्रथमानि आसन्न देहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरशास्य विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाविदद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्यात्पति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवाग्रे तदब्रुवन् जस्त्वेवं ब्राह्मणो विद्या तस्य देवासन्वसे श्रीश्च ते लक्ष्मी च पत्न्यां वहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाण मुम्मयि खाण सर्वलोकं मयि खाण हरिः ओम ओं भूः ओं भुवः ओं स्वः ओं नमस्ते रुद्रमन्यवौतो तैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवातनुरघोरा पापकाशिनीतया नस्तन्वासन्तमया गिरिशन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरितृताङ्कुर्माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छावतामसि यथानः सर्वमिज्जगदयक्ष्मगुंसुमनाशत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिकक अहिंस सर्वाञ्जम्भयः सर्वाश जातु धान्यो धराचिः पराशुभ असौजस्ताम्रो वरुणौ त बभ्रुः सुमङ्गलः ये चैनगुं रुद्राभितो दिक्षुश्रिताः सहस्रशो वैखागुं हेडयीमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जाम् जास्यते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणमा उत अनेसन्नस्य जायिखव आभुरस्य निखङ्गधिः जाते हेतिर्मी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान्नुक्तो विश्वतः अथौजे खुदिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षसते खुदे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भकं मानोक्षन्तमुत मानोक्षितं मानो वधीः पितरं मोत मातरं मानः प्रियासन्नो रुद्ररीरिखः मानस्तोकेतनये मानयायुखि मानो गोखुमानो अश्वेखुरीरिखः मानो वीरानुद्रभामिनो वधीरविखमन्तः सदमित्वा हवामहे ओं स्वः ओं भुवः ओं भूः हरिः ओं ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहोजो मयि प्राणापानौ जन्मे छिद्रं चक्षुषो हृदयस्य मनसो वाति
तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य यस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कयानश्चित्रया भुवदूती सदा वृधः सखा कया सचिष्ठया वृता कस्त्वा सत्यो मदानामगुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभीखुणः सखीनामविता जरित्रिणां शतं भवास्यूतिभिः कया त्वन्नहूत्याभिप्रबन्धसे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवता गुंषन्नस्तपतु सूर्यः सन्नः कनिकृतद्देवः पर्जन्यो अभिवरेखतु अहानिशं भवन्तु नः सगुंरात्रिः प्रतिधीयतां सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रापूखणा वाजसातौ शमिन्द्रा सोमाशुविताय संजोः सन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथिविनो भवानिक्षरा निवेशनि यच्छानः सर्वसप्रथाः आपो हिष्टामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमोरसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवोजस्य छयाय जिन्वथ आपो जनजथाचनः यवहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्विगुंहमा मित्रस्य मा चक्षुखा सर्वाणि भूतानि समीक्षन्तां मित्रस्याहं चक्षुखा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुखा समीक्षामहे धृते द्विगुंहमा जोक्ते संदृशिजीव्या संजोक्ते संदृशिजीव्यासं नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैत्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप ओखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जो अस्मान् द्वेष्टियं च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात् हरिः ॐ स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूखा विश्ववेदाः स्वस्ति नस्तारक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओखधीकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु महजम् ॐ विष्णोरराटमशि विष्णोः स्नप्तेस्तु विष्णोः शूरशि विष्णोर्ध्रुवोषि वैष्णवमशि विष्णवे त्वा ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम ओम शिवो नाम सुस्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ओम विश्वानि देव सवितर्दुरितानि पराशुभ जद्भद्रं तन्नयाशुभ ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओम सर्वेखां वा एकवेदानागुंरसो यस्सां सर्वेखां एवैनमेतद्वेदानागुंरसेनाभिखिञ्चति ओम श्री सांब सदाशिवाय नमः। अथ संक्षिप्तरुद्रीपाठः। अथ ध्यानम्। ओम वन्दे देव उमापतिं सुरगुरुं वन्दे जगत्कारणं
वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं शिवशङ्कराय नमः। हरिः ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुब्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिः ककुप्सूचिभिः संयन्तु त्वा द्विपदाजाश्च चतुष्पदास्त्रिपदाजाश्च खट्पदाः विछन्दाजाः सछन्दाः सूचिभिः संयन्तु त्वा सहस्तोमाः सह छन्दसयावृतः सह प्रेमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदृश्य धीरानुवालेभिरेरथियो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवन्तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृणवन्ति विदथे खुधीराः जदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुतचेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथनाभाविपाराः यस्मिन् चित्तगुं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्यानि नीयते भीषु विर्वार्जिनैव हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ओम सहस्रशेरिखा पुरुषः सहस्राक्षः सहस्रपात् सभूमिगुं सर्वतस्पृत्वा ततिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं हुतामृतत्वस्येषानो यदन्नेनातिरोहति एतावानस्य महिमातो जायांश्च पुरुषः पादोश्य विश्वाभूतानि त्रिपादश्यामृतं दिवि त्रिपादूर्धौ दैत्पुरुषः पादोषेह भवत् पुनः ततो विख्वं विक्रामस्सासनानसने अभि ततो विराट जायत विराजो अधिपुरुषः सजातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यं पशुंस्ताश्चक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वाजायन्त जे केचोभयादतः गावोह जग्गिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः कि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा यजन्त साध्यारिखजश्च जे यत्पुरुषं व्यदधुः कतिधाप्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरूतदस्य जद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुंशिष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् कल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्मैधुमः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानानवधनन् पुरुषं पशुं यदनेन यदनिमयजन्त देवास्तानि धर्माणि प्रथमानि आसन्न देहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरशास्य विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाविदद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्यात्पति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवाग्रे तदब्रुवन्न जस्त्वेवं ब्राह्मणो विद्या तस्य देवासन्वसे श्रीश्च ते लक्ष्मीश पत्न्यां वहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तं इष्णन्निखाण मुम्मयि खाण सर्वलोकं मयि खाण। हरिः ओम ओम भूः ओम भुवः ओम स्वः ओम नमस्ते रुद्रमन्यभौतो तैखवे नमः बाहुभ्यां तते नमः
जाते रुद्रशिवा तनूरघोरा पापकाशिनीतया नस्तन्वा सन्तमया गिरिशन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरितृताङ्कुर्माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छावतामसि यथा नः सर्वमिज्जगदयक्ष्मगुंसुमनाशत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिकक अहिंस सर्वाञ्जम्भयः सर्वाश जातु धान्योदराचिः पराशुभ असौजस्ताम्रो वरुणौत बभ्रुः सुमङ्गलः ये चैनकुं रुद्राभितो दिक्षुश्रिताः सहस्रशो वैखागुं हेडयीमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयाति नः नमोऽस्तु नीलग्रीवाय सहस्राख्याय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जाम् जासते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विसल्यो बाणमा उत अनेसन्नस्य जाइखव आभुरस्य निखङ्गधिः जाते हेतिर्मी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तो विश्वतः अथौजे खुदिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षसते खुदे निशीर्य सल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाया नातताय विष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भकं मानो क्षन्तमुत मानोक्षितं मानो वधीः पितरं मोत मातरं मानः प्रियासन्नो रुद्ररीरिखः मानस्तोकेतनये मानयायुखि मानो गोखुमानो अस्वेखुरीरिखः मानो वीरानुद्रभामिनो वधीरविखमन्तः सदमित्वा हवामहे ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहोजो मयि प्राणापानौ जन्मे छिद्रं चक्षुषो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य यस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कयानश्चित्रया भुवदूती सदा वृधः सखा कया सचिष्ठया वृता कस्त्वा सत्यो मदानाम गुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभीखुणः सखीनामविता जरित्रिणां सतं भवास्यूतिभिः कया त्वन्नहूत्याभिप्रमन्दशे वृखन्न कयास्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुरुक्रमः सन्नो वातः पवता गुंसन्नस्तपतु सूर्यः सन्नः कनिकृतद्देवः पर्जन्यो अभिवरेखतु अहानिशं भवन्तु नः सगुंरात्रिः प्रतिधीयतां सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रापूखणा वाजसातौ शमिन्द्रा सोमासुविताय संजोः सन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथिविनो भवानिक्षरा निवेशनि यच्छानः सर्मसप्रथाः आपोहिष्टामयो भुवस्तानऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवोजश्च छयाय जिन्वथ आपो जनजथा च नः यौहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्विगुंहमा मित्रस्य मा चक्षुखा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुखा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुखा समीक्षामहे धृते द्विगुंहमा जोक्ते सन्दृशिजीव्या संजोक्ते सन्दृशिजीव्यासम् नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैत्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप ओखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जो अस्मान् द्वेष्टियं च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः सतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात्त हरिः ॐ स्वस्ति न इन्द्रो
वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओखधीकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु महजम् ॐ विष्णोरराटमशि विष्णोः स्नप्तेस्तु विष्णोः शूरशि विष्णोर्ध्रुवोषि वैष्णवमशि विष्णवे त्वा ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम् ॐ शिवो नाम शिश्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ॐ विश्वानि देव सवितर्दुरितानि पराशुभ यद्भद्रं तन्नयाशुभ ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वेखां वा एकवेदानागुंरसो यस्सां सर्वेखाम् एवैनमेतद्वेदानागुंरसेनाभिखिञ्चति ॐ श्री सांब सदाशिवाय नमः। अथ संक्षिप्तरुद्रीपाठः। अथ ध्यानम्। ॐ वन्दे देव उमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं। शिवशङ्कराय नमः। हरिः ओम। गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुब्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः संयन्तु त्वा द्विपदाजाश्च चतुष्पदास्त्रिपदाजाश्च खट्पदाः विछन्दाजाश्च सछन्दाः सूचिभिः संयन्तु त्वा सहस्तोमाः सह छन्दसयावृतः सह प्रेमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरानुवालेभिरे रथियो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवन्तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृणवन्ति विदथे खुधीराः जदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठितारथनाभाविपाराः यस्मिन् चित्तगुं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानि वजन्मनुख्यानि नीयते भीषु विर्वार्जिनैव हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ओम। सहस्रशेरिखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतः स्मृत्वा ततिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येषानो जदन्नेनातिरोहति एतावानस्य महिमातो जायांश्च पुरुषः पादोश्च विश्वा भूतानि त्रिपादश्यामृतं दिवि त्रिपादूर्धौ दैत्पुरुषः
परितः पादोषेह भवत् पुनः ततो विख्वं विक्रामस्सासनानसने अभि ततो विराट जायत विराजो अधिपूरुखः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यम् पशुंस्ताश्चक्रे वायव्यानारण्या ग्राम्याश्चजे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वाजायन्त जे केचो भयादतः गावोह जग्गिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः कि प्रोक्षन् पुरुखं जातमग्रतः तेन देवाय जन्त साध्यारिखजश्चजे यत्पुरुखं व्यदधुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीद्बाहुराजन्यः कृतः ऊरूतदस्य जद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुंशिष्णोर्द्यौभौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् कल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्मैधुमः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानानवधनन् पुरुखं पशुं यदनेन यदनिमयजन्त देवास्तानि धर्माणि प्रथमानि आसन्न देहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरशास्य विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाविदद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्यात्पति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवाग्रे तदब्रुवन्न जस्त्वेवं ब्राह्मणो विद्या तस्य देवासन्वसे श्रीश्च ते लक्ष्मीश पत्न्यां वहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाण मुम्मयि खाण सर्वलोकं मयि खाण हरिः ॐ भूः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यवौतो तैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवातनुरघोरा पापकाशिनीतया नस्तन्वासन्तमया गिरिशन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरितृताङ्कुर्माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छावतामसि यथानः सर्वमिज्जगदयक्ष्मगुंसुमनाशत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिकक अहिंस सर्वाञ्जम्भयः सर्वाश जातु धान्यो धराचिः पराशुभ असौजस्ताम्रो वरुणौत बभ्रुः सुमङ्गलः ये चैनगुं रुद्राभितो दिक्षुश्रिताः सहस्रशो वैखागुं हेडयीमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राख्याय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जाम् जास्यते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणमा उत अनेसन्नस्य जाइखव आभुरस्य निखङ्गधिः जाते हेतिर्मी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान्नुक्तो विश्वतः अथौजे खुदिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षसते खुदे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धिष्णवे उभाभ्यामुतते नमो बाहुभ्यान्तव धन्वने मानो महान्तमुत मानो अर्भकं मानोक्षन्तमुत मानोक्षितं मानो वधीः पितरं मोत मातरं मानः प्रियासन्नो रुद्ररीरिखः मानस्तोकेतनये मानयायुखि मानो गोखुमानो अश्वेखुरीरिखः मानो वीरानुद्रभामिनो वधीरविखमन्तः शतमितुवा हवामहे ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहोजो मयि प्राणापानौ जन्मे छिद्रं चक्षुषो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य यस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कयानश्चित्रया भुवदूती सदा वृधः सखा कया सचिष्ठया वृता कस्त्वा सत्यो मदानामगुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभीखुणः सखीनामविता जरित्रिणां शतं भवाश्यूतिभिः कया त्वन्नोत्याभिप्रबन्धसे वृखन्न कया स्तोत्रिभ्य आभर
पर इंद्रो विश्वस्य राजति सन्नो अस्तु द्विपदे संचतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इंद्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवता गुंसन्नस्तपतु सूर्यः सन्नः कनिकृतद्देवः पर्जन्यो अभिवरेखतु अहानिशं भवन्तु नः सगुंरात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रापूखणा वाजसातौषमिन्द्रा सोमासुविताय संजोः सन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथिविनो भवानिक्षरा निवेशनि यच्छानः सर्वसप्रथाः आपो हिष्टामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वह शिवतमोरसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवोजश्च छयाय जिन्वथ आपो जनजथाचनः यवहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्विगुंहमा मित्रस्य मा चक्षुखा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुखा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुखा समीक्षामहे धृते द्विगुंहमा जोक्ते संदृशिजीव्या संजोक्ते संदृशिजीव्यासम् नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैत्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप ओखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जो अस्मान् द्वेष्टियं च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात् हरिः ओम स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय ओखधीकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु महजम् ओम विष्णोरराटमशि विष्णोः स्नप्तेस्तु विष्णोः शूरशि विष्णोर्ध्रुवोषि वैष्णवमशि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्सु मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम ओम शिवो नाम सुस्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ओम विश्वानि देव सवितर्दुरितानि पराशुभ जद्भद्रं तन्नयाशुभ ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओम सर्वेखां वा एकवेदानागुंरसो यस्सां सर्वेखां एवैनमेतद्वेदानागुंरसेनाभिखिञ्चति ओम श्री सांब सदाशिवाय नमः। अथ संक्षिप्तरुद्रीपाठः। अथ ध्यानम्। ओम वन्दे देव उमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं। शिवशङ्कराय नमः।
हरिः ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुब्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिः ककुप्सूचिभिः संयन्तु त्वा द्विपदाजाश्च चतुष्पदास्त्रिपदाजाश्च खट्पदाः विछन्दाजाश्च सछन्दाः सूचिभिः संयन्तु त्वा सहस्तोमाः सह छन्दसयावृतः सह प्रेमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदृश्य धीरानुवालेभिरेरथियो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवन्तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृणवन्ति विदथे खुधीराः जदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथनाभाविपाराः यस्मिन् चित्तगुं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्यानि नीयते भीषु विर्वार्जिनैव हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ओम सहस्रशेरिखा पुरुषः सहस्राक्षः सहस्रपात् सभूमिगुं सर्वतस्पृत्वा ततिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं उतामृतत्वस्येषानो जदन्नेनातिरोहति एतावानस्य महिमातो जायांश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादश्यामृतं दिवि त्रिपादूर्धौ दैत्पुरुषः पादोषेह भवत् पुनः ततो विख्वं विक्रामस्सासनानसने अभि ततो विराट जायत विराजो अधिपुरुषः सजातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यं पशुंस्ताश्चक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वाजायन्त जे केचो भयादतः गावोह जग्गिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः कि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा यजन्त साध्यारिखजश्च जे यत्पुरुषं व्यदधुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरुतदस्य जद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुंशिष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् कल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्मैधुमः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानानवधनन् पुरुषं पशुं यदनेन यजन्मयजन्त देवास्तानि धर्माणि प्रथमानि आसन्न देहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरशास्य विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाविदद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्यात्पति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवाग्रे तदब्रुवन्न जस्त्वेवं ब्राह्मणो विद्या तस्य देवासन्वसे श्रीश्च ते लक्ष्मीश पत्न्यां वहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तं इष्णन्निखाण मुम्मयि खाण सर्वलोकं मयि खाण हरिः ओम ओम भूः ओम भुवः ओम स्वः ओम नमस्ते रुद्रमन्यभौतो तैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवातनुरघोरा पापकाशिनीतयानस्तन्वासन्तमया गिरिशन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते विभर्षस्तवे शिवाङ्गिरितृताङ्कुर्माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छावतामसि यथा नः सर्वमिज्जगदयक्ष्मगुंसुमनाशत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिकक अहिंस सर्वाञ्जम्भयः सर्वाश जातु धान्योदराचिः पराशुभ असौजस्ताम्रो वरुणौ त बभ्रुः सुमङ्गलः ये चैन
गुं रुद्राभितो दिक्षुश्रिताः सहस्रशो वैखागुं हेडईमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जाम् जास्यते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणमा उत अनेसन्नस्य जाइखव आभुरस्य निखङ्गधिः जाते हेतिर्मी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तो विश्वतः अथौजे खुदिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षसते खुदे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाया नातताय विष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भकं मानो क्षन्तमुत मानोक्षितं मानो वधीः पितरं मोत मातरं मानः प्रियासन्नो रुद्ररीरिखः मानस्तोकेतनये मान आयुखि मानो गोखुमानो अश्वेखुरीरिखः मानो वीरानुद्रभामिनो वधीरविखमन्तः सदमित्वा हवामहे ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहोजो मयि प्राणापानौ जन्मे छिद्रं चक्षुषो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य यस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कयानश्चित्रया भुवदूती सदा वृधः सखा कया सचिष्ठया वृता कस्त्वा सत्यो मदानाम गुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभीखुणः सखीनामविता जरित्रिणां शतं भवास्यूतिभिः कया त्वन्नौत्याभिप्रमन्दशे वृखन्न कयास्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवता गुंसन्नस्तपतु सूर्यः सन्नः कनिकृतद्देवः पर्जन्यो अभिवरेखतु अहानि सम्भवन्तु नः सगुंरात्रिः प्रतिधीयतां सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रापूखणा वाजसातौ शमिन्द्रा सोमासुविताय संजोः सन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथिविनो भवानिक्षरा निवेशनि यच्छानः सर्मसप्रथाः आपो हिष्टामयो भुवस्तानौर्जे दधातन महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवोजश्च छयाय जिन्वथ आपो जनजथा च नः यौहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्विगुंहमा मित्रस्य मा चक्षुखा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुखा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुखा समीक्षामहे धृते द्विगुंहमा जोक्ते सन्दृशिजीव्या संजोक्ते सन्दृशिजीव्यासम् नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैत्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप ओखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जो अस्मान् द्वेष्टियं च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात् हरिः ॐ स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओखधीकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ॐ विष्णोरराटमशि विष्णोः स्नप्तेस्तु विष्णोः शूरशि विष्णोर्ध्रुवोषि वैष्णवमशि विष्णवे त्वा ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे
भवे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः। श्रेष्ठाय नमो रुद्राय नमः। कालाय नमः। कलविकर्णाय नमो बलविकर्णाय नमो। बलाय नमो बलप्रमथनाय नमः। सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम। ओम शिवो नाम शश्वतिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः। निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय। ओम विश्वानि देव सवितर्दुरितानि पराशुभ यद्भद्रं तन्नयाशुभ। ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ओम सर्वेखां वा एकवेदानागुंरसो यस्साम सर्वेखां एवैनमेतद्वेदानागुंरसेनाभिखिञ्चति। ओम शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टसुशान्तिर्भवतु। नमः पार्वतीपतये हर हर महादेव। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। अनेन कृतेन श्री रुद्राभिषेककर्मणा श्री भवानी शंकर महारुद्रः प्रियतां न मम। ओम श्री सांब सदा शिवार्पणमस्तु। हर हर महादेव हर हर महादेव हर हर महादेव शंभो। ओम श्री हरेश्वर महादेवाय नमः। ओम